अभिवादये अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। संस्कृतप्रियाः दर्शकाः विश्व संस्कृत दिवस समायोजनात् परं संस्कृत सप्ताहस्य अनुषंगेण अनेके गणमान्याः संस्कृतं स्वविचारान् प्रस्तुवन्तः सन्ति। उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः तावत् भारतीय ज्ञान परंपरा माहात्म्य दृष्ट्या संस्कृतस्य अध्ययन शोधाद्यनिवार्यतां सबलं निरूपितवान्। संस्कृत भाषा भारतीय ज्ञान परंपराया भारतीय संस्कृते च आधारभूता अस्ति। भारतीय संस्कृते संरक्षणार्थं संस्कृत भाषाया अध्ययनम् अतीव आवश्यकम्। अस्मिन् सप्ताहे वयं संस्कृतस्य महत्त्वं स्मरान् संस्कृत वाङ्मयस्य अमृतधाराया च अनुभवं कुर्मः। विद्यालयेषु गृहेषु सर्वत्र संस्कृतस्य प्रचारं कुर्मः। संस्कृत शिक्षाया विकासाय राज्य सर्वकारः सदा तत्पर अस्ति। अयं सप्ताह न केवलम् उत्सव अपितु संस्कृत संजीवनस्य आरम्भः अस्ति। अनेके प्रसिद्धाः अभिनेतारः अपि संस्कृतेन परोक्षापरोक्षतः प्रभाविताः प्रेरिताः अपि समये समये संस्कृत प्रशंसां कुर्वन्ति। तावत् कालीन भैया इत्यादि पात्राणां माध्यमेन स्वीयोत्कृष्टाभिनयकौशलेन सर्वत्र श्लाघितः श्रेष्ठः अभिनेता पंकज त्रिपाठी अपि संस्कृतश्लोकान् उच्चारयन् संस्कृतसप्ताह समायोजने संस्कृतप्रियेषु जनेषु विशेषोत्साहं समुत्पादितवान्। नमस्ते, सुप्रभातम्। जयतु संस्कृतं जयतु भारतम्, भवतु भारतं विश्वपोषकम्। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृत मातरम्। तावत् संस्कृत सप्ताह समायोजनस्य ऐषमः क्रमे प्रसिद्धः क्रिकेट क्रीडकचरः भूतपूर्वः भारतीय दलनायकः च अनिल कुम्बले अपि सपत्नीकः संस्कृतया वाचा एव संस्कृतविषये सर्वान् उद्बोधितवान्। वस्तुतः संस्कृतभारत्या एतस्मिन् क्रमे अनेके विशिष्टाः जनाः संस्कृतं प्रति विशिष्य प्रेरिताः सन्ति। तेषु एव जनेषु अनिल कुम्बले अथ तस्याः पत्नी चेतना कुम्बले इत्यसौ च विशिष्यान्तर्भवतः। तावत् कुम्बले दम्पती निवेदितवान् विचारान् श्रुत्वा ज्ञात्वा च संस्कृतसप्ताह समायोजन प्रसंगे संस्कृतविषये विशिष्य जनजागरणं जायेत इत्युद्देश्येन तदेव चलच्चित्राङ्कनं वयं सर्वेभ्यः संस्कृतानुरागिभ्यः प्रदर्शयामः। सर्वेभ्यः नमस्कारः। सर्वेभ्यः विश्व संस्कृत दिनस्य संस्कृत सप्ताहस्य च हार्दाः शुभकामनाः। संस्कृत भाषा ज्ञानभाषा अस्ति, किन्तु बहु कठिना नास्ति। स्वल्पेन प्रयत्नेन वयं संस्कृतेन सम्भाषणं कर्तुं शक्नुमः। संस्कृतम् अस्माकम् अभिमानस्य विषयः। संस्कृतेन भारतस्य एकात्मता रक्षिता भवति। अस्माकं परम्पराम् अवगन्तुं संस्कृतम् अनिवार्यम्। मेधाशक्तिः स्मरणशक्तिः च संस्कृतेन वर्धते। अतः सर्वे अपि संस्कृतस्य अध्ययनम् अवश्यं कुर्वन्तु इति निवेदनम्। अधुना तु पठनार्थं बहवः उपायाः सन्ति। तेषाम् उपयोगं कुर्मः चेत् महान् लाभः भविष्यति। वदतु संस्कृतं, जयतु भारतं, जयतु संस्कृतं विश्वपोषकम्। संस्कृत दिवस सप्ताह माहात्म्य पुरस्करणादि संदर्भे न केवलं भारतीयाः प्रत्युत वैदेशिकाः अपि न कथमपि पृष्ठवर्तिनः। अत्र क्रमे विदेशस्थानां भारतवंशजानाम् अपि वैशिष्ट्यं। तावत् तेषु एव एकतमः ऑस्ट्रेलिया देशस्थः भारतवंशजः वार्तावार्तावल्योः संस्कृतप्रसारणवैशिष्ट्यमपि शुभकामना प्रसंगे प्रस्तुतवान्। इयं संस्कृत वार्ता संस्कृतेन अस्मान् ऑस्ट्रेलिया देशे स्थितान् संस्कृतानुरागिणः भारतात् संयोजयति। यथा अतीतेषु वार्तावली अस्मान् नन्दयति स्म, तथा भविष्ये अपि नन्दयतु। संस्कृतं जननी भूत्वा धारयत्यखिलं जगत्, संस्कृताद् एव सम्पृक्ता वयं भारतवंशजाः। दिल्ली प्रशासनस्य प्राच्यविद्या प्रतिष्ठानेन श्रीराम ऋषि संस्कृत गुरुकुल कराला इत्यत्र सांस्कृत माहात्म्य प्रदर्शनम् उपलक्ष्य
पथसञ्चलन समारोहादीनाम् आयोजनं विहितम्। एतस्मिन् अवसरे गुरुकुलछात्रैः जयतु संस्कृतम् इत्युद्घोषैः सह करालक्षेत्रस्य भ्रमणं विहितम् अथ समाजे तैः संस्कृतस्वरः विशिष्य संश्रावितः। संस्कृतसमारोहे एतस्मिन् प्राच्यविद्याप्रतिष्ठानस्य निदेशकः डॉक्टर जीतरामभट्टः प्रतिपादितवान् यत् भारतीयायाः संस्कृतेः तदाधृतज्ञानपरम्परायाः च आधारः संस्कृतम्। अतः प्रत्येकमपि भारतीयः कर्तव्यबोधदृष्ट्या संस्कृतं ज्ञातुं तद्व्यवहर्तुं च नूनं प्रयतेत इति। आनन्दपुरस्थे श्री सद्गुरु संकल्प संस्कृत वेद विद्यापीठे संस्कृत सप्ताहानुगुणं विविधाः कार्यक्रमाः आयोज्यमानाः। यतः संस्कृतं न भाषामात्रं प्रत्युत प्राचीन ज्ञान विज्ञानाध्यात्मानां कोशस्वरूपम्। अतः एतस्य भाषाविशेषस्य संरक्षणं संवर्धनं च अस्माकं सांस्कृतिकरिक्थजाताय अनिवार्यम् इत्युद्देश्येन सह विद्यापीठे समेषां हि सांस्कृतिकादिकार्यक्रमाणाम् आयोजनं जायमानम्। समग्रस्यापि आयोजनस्य लक्ष्यं तु भारतीयसंस्कृतेः सर्वतः अभिवर्धनम् अथ संस्कृतगतज्ञानविज्ञानराशेः सर्वत्र प्रसारणमस्ति। वस्तुतः संस्कृतं राष्ट्रस्य आत्मा, वेदानां जननी, संस्कृतिसभ्यतागतज्ञानस्य आद्यं च स्रोतः इत्येतदेव तथ्यमत्र विविधकार्यक्रमैः परिलक्ष्यमाणम्। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।